తమ్ముడు ముక్తిను తలపాటి వాసు దీపలక్ష్మి స్తోత్రాన్ని నూట ఎనిమిది శ్లోకాలని పంపించాడు అవి ఆలపిస్తున్నాను బంధుమిత్రులందరికీ నమస్కరిస్తూ దేవతలు నివాసస్థానం దీపం ప్రతిరోజు దీపం వెలిగించి అందులో లక్ష్మీదేవిని భావిస్తూ సకల కార్యసిద్ధికి సంబంధించిన ఈ నూట ఎనిమిది స్తోత్రాలతో పారాయణ చేసి ధ్యానిస్తే మీ అభీష్టం నెరవేరుతుంది ఒకటి నుంచి మొదలు పెడుతున్నాను దీపలక్ష్మి నమస్తుభ్యం సర్వమంగళ ఆయురారోగ్య ఐశ్వర్యం యావజ్జీవమరోగతాం ఓం హ్రీం శ్రీ హ్రీం దీపలక్ష్మి దేవ్యే న दीपदेवी महादेवी सर्वविद्याप्रकाशिनी विद्यां देहि श्रियं देहि सर्वकाम काम्यांश्च देहि मे ॐ ह्रीं श्रीं ह्रीं देव्ये नमः नमस्तुभ्यं सर्वदेवस्वरूपिणी सौख्यं देहि बलं देहि साम्राज्यं देहि मे सदा ॐ ह्रीं श्रीं ह्रीं दीपज्योतिषे नमः नमस्तुभ्यं सर्वशक्तिविलासिनी देहि धनं देहि विद्यां देहि महेश्वरी ॐ ह्रीं श्रीं ह्रीं ज्योतिलक्ष्म्यै नमः आदिलक्ष्मी नमस्तुभ्यं सर्वशक्तिस्वरूपिणी गृहं देहि फलं देहि ध्यानं देहि सुरेश्वरी ॐ ह्रीं श्रीं ह्रीं आदिलक्ष्मै नमः धनलक्ष्मी नमस्तुभ्यं धनधान्यविवर्धिनी धान्यं देहि धनं देहि राज्यं देहि रमेश्वरी ॐ ह्रीं श्रीं ह्रीं धनलक्ष्मै नमः धान्यलक्ष्मी नमस्तेस्तु दानशीलस्वरूपिणी श्रियं देहि गृहं देहि ग्रीहि देहि धनेश्वरी ॐ ह्रीं श्रीं ह्रीं धान्यलक्ष्मै नमः विद्यालक्ष्मी नमस्तेस्तु सर्वविद्यप्रदायिनी विद्यां देहि जयं देहि सर्वत्र विजयं सदा ॐ ह्रीं श्रीं ह्रीं विद्यालक्ष्मै नमः धैर्यलक्ष्मी नमस्तुभ्यं सर्वसौर्यप्रदायिनी वीर्यं देहि जयं देहि धैर्यं देहि श्रियेश्वरी ॐ ह्रीं श्रीं ह्रीं धैर्यलक्ष्मी नमः जयलक्ष्मी नमस्तुभ्यं सर्वत्र जयदायिनी जयं देहि श्रियं देहि विजयं देहि मे सदा ॐ ह्रीं श्रीं ह्रीं जयलक्ष्मी नमः विजयलक्ष्मी नमस्तेऽस्तु सर्वत्र विजयं वहे वीर्यं देहि वरं देहि सौर्यं देहि जनेश्वरी ॐ ह्रीं श्रीं ह्रीं विजयलक्ष्मी नमः वीरलक्ष्मी नमस्तुभ्यं वीरधीरविदायिनी धैर्यं देहि जयं देहि वीर्यं देहि जयेश्वरी ॐ ह्रीं श्रीं ह्रीं वीरलक्ष्मी नमः राज्यलक्ष्मी नमस्तुभ्यं सर्वसाम्राज्यदायिनी राज्यं देहि श्रियं देहि राजेश्वरी नमोऽस्तु ते ॐ ह्रीं श्रीं ह्रीं राज्यलक्ष्मी नमः वरलक्ष्मी नमस्तेऽस्तु सौमाङ्गल्यविवर्धिनी मेधां देहि प्रियं देहि माङ्गल्यं देहि मे सदा ॐ ह्रीं श्रीं ह्रीं वरलक्ष्मै नमः हेमलक्ष्मी नमस्तुभ्यं कनकवर्णस्वरूपिणी श्रियं देहि धनं देहि हिरण्यं देहि मे सदा ॐ ह्रीं श्रीं ह्रीं हिरलक्ष् हिरण्यलक्ष्मै नमः गृहलक्ष्मी नमस्तुभ्यं शङ्खपद्मनिधीश्वरी शान्तिं देहि श्रियं देहि यशो देहि द्विषोजहि ॐ ह्रीं श्रीं ह्रीं गृहलक्ष्मै नमः अन्नलक्ष्मी नमस्तुभ्यम् अन्नपूर्णस्वरूपिणी अन्नं देहि घृतं देहि इष्टान्नं देहि मे सदा ॐ ह्रीं श्रीं ह्रीं अन्नलक्ष्मै नमः गोलक्ष्मी नमस्तेऽस्तु गोवर्धनधरप्रिये गवां देहि प्रियं देहि सर्वं देहि शिवेश्वरी ॐ ह्रीं श्रीं ह्रीं गोलक्ष्मै नमः कीर्तिलक्ष्मी नमस्तुभ्यम् आदिमूलप्रियेश्वरी कीर्तिं देहि शुभं देहि शोभनं देहि मे सदा ॐ ह्रीं श्रीं ह्रीं कीर्तिलक्ष्मी नमः सन्तानलक्ष्मी नमस्तुभ्यं सर्वसौभाग्यदायिनी देहि धनं देहि देहि सुधेश्वरी ॐ ह्रीं श्रीं ह्रीं सन्तानलक्ष्मी नमः रूपलक्ष्मी नमस्तुभ्यं सौन्दर्यलहरीश्वरी रूपं देहि प्रियं देहि लावण्यं देहि मे सदा ॐ ह्रीं श्रीं ह्रीं ौन्दर्यलक्ष्मै नमः भोगलक्ष्मी नमस्तुभ्यं सर्वसन्तोषदायिनी भोगं देहि श्रियं देहि सौभाग्यं देहि मे सदा ॐ ह्रीं श्रीं ह्रीं भोगलक्ष्मी नमः भाग्यलक्ष्मी नमस्तुभ्यं सर्वसौभाग्यशालिनि मतिं देहि गतिं देहि मङ्गलं देहि मे सदा ॐ ह्रीं श्रीं ह्रीं भाग्यलक्ष्मी नमः सीतालक्ष्मी नमस्तुभ्यं रामानन्दप्रदायिनि पतिं देहि प्रियं देहि भर्तारं देहि मे सदा ॐ ्रीं श्रीं ह्रीं सीतालक्ष्मै नमः पुष्टिलक्ष्मी नमस्तेऽस्तु सर्वसन्तुष्टिकारिणि पुष्टिं देहि दृढं देहि पुत्रवृद्धिप्रदायिनी ॐ ह्रीं श्रीं ह्रीं पुष्टिलक्ष्मी नमः तुष्टिलक्ष्मी नमस्तुभ्यं नारायणसमाश्रिते तुष्टिं देहि मतिं देहि दुष्टारिष्टनिवारिणी ॐ ह्रीं श्रीं ह्रीं तुष्टिलक्ष्म्यै नमः कान्तिलक्ष्मी नमस्तुभ्यं सर्वशोभनकारिणी कान्तिं देहि प्रियं देहि सर्वकामार्थसाधके ॐ ह्रीं श्रीं ह्रीं कान्तिलक्ष्मी नमः राधालक्ष्मी नमस्तुभ्यं वेणुगा वेणुगानविनोदिनी मेधां देहि प्रियं देहि महामङ्गलरूपिणी ॐ ह्रीं श्रीं ह्रीं राधालक्ष्मी नमः शान्तिलक्ष्मी नमस्तेऽस्तु परब्रह्मस्वरूपिणी शान्तं देहि यशो देहि देहि मे ॐ ह्रीं श्रीं ह्रीं शान्तिलक्ष्मी नमः मेधालक्ष्मी नमस्तुभ्यं मधुसूदनकामिनी बुद्धिं देहि श्रियं देहि महामेधाराव देहि मे ॐ ह्रीं श्रीं ह्रीं मेधालक्ष्मै नमः प्रज्ञालक्ष्मी नमस्तेस्तु प्रधानपुरुषेश्वरी मेधां देहि कृपां देहि महीं देहि जनेश्वरी ॐ ह्रीं श्रीं ह्रीं प्रज्ञालक्ष्मै नमः भूमिलक्ष्मी नमस्तेस्तु सर्व सर्वसस्यप्रदायिनी महिन्देहि श्रियं देहि ॐ ह्रीं श्रीं ह्रीं भूलक्ष्मी नमः भुवनलक्ष्मी नमस्तेऽस्तु भुवनेश्वरि नमोऽस्तु ते सस्यं देहि धनं देहि भवनं देहि मे सदा ॐ क्रीं श्रीं श्रीं भुवनलक्ष्मी नमः दयालक्ष्मी नमस्तेऽस्तु दामोदरप्रियङ्करी दयां देहि कृपां देहि धरणीधरवल्लभे ॐ ह्रीं श्रीं ह्रीं दयालक्ष्मी नमः सुभलक्ष्मी नमस्तुभ्यं नमस्तु सुभप्रदगृहेश्वरी सुभं देहि धनं देहि शोभनं देहि मे सदा ॐ ह्रीं श्रीं ह्रीं शुभलक्ष्मी नमः क्षेमलक्ष्मी नमस्तुभ्यं सर्वक्षेत्रनिवासिनी क्षेमं देहि श्रियं देहि योगक्षेमं महेश्वरी ॐ ह्रीं श्रीं ह्रीं क्षेमलक्ष्मी नमः लाभलक्ष्मी नमस्तुभ्यं ललिते परमेश्वरी लाभं देहि धनं देहि कारुण्यं देहि मे सदा ॐ ह्रीं श्रीं ह्रीं लाभलक्ष्मै नमः गजलक्ष्मी नमस्तुभ्यं गृहलक्ष्मी नमोऽस्तु ते गृहं देहि श्रियं देहि गजेन्द्रवरदाश्रिते ॐ ह्रीं श्रीं ह्रीं गजलक्ष्मी नमः कृपालक्ष्मी नमस्तुभ्यं कृष्णपत्नी नमोऽस्तु ते कृपां देहि दयां देहि गरुडध्वजवल्लभे ॐ ह्रीं श्रीं ह्रीं कृपालक्ष्मी नमः बिल्वलक्ष्मी नमस्तुभ्यम् अच्युतप्राणनायके सौख्यं देहि ध्रुवं देहि आरोग्यं देहि मे सदा ॐ ह्रीं श्रीं ह्रीं आरोग्यलक्ष्मी दुर्गा नमः दुर्गालक्ष्मी नमस्तेस्तु चण्डमुण्डविनाशिनी सुखं देहि दयां देहि विजयं देहि मे सदा ॐ ह्रीं श्रीं ह्रीं दुर्गालक्ष्मै नमः रसलक्ष्मी नमस्तुभ्यं मधुरापुरवासिने दीनमे दीनमयि दीनेमयि कृपां कृत्वा मधुरं देहि मे सदा ॐ ह्रीं श्रीं ह्रीं रसलक्ष्मै नमः स्थिरलक्ष्मी नमस्तुभ्यं श्रीधरप्रियभामिनि भक्तिं देहिं प्रियं देहि मुक्तिमार्गप्रदर्शिनी ॐ ह्रीं श्रीं ह्रीं स्थिरलक्ष्मी नमः द्वारलक्ष्मी नमस्तुभ्यं द्वारकानायकप्रिये श्रियं देहि गृहं देहि देहि मे भवनं सदा ॐ ह्रीं श्रीं ह्रीं द्वारलक्ष्मै नमः सत्यलक्ष्मी नमस्तुभ्यं नित्यकल्याणदायिनी क्षेमं देहि वरं देहि साम्राज्यं देहि मे सदा ॐ ह्रीं श्रीं ह्रीं सत्यलक्ष्मै नमः योगालक्ष्मी नमस्तुभ्यं सिद्धिबुद्धिप्रदायिनि भोगं देहि सुखं देहि योगसिद्धिं च देहि मे ॐ ह्रीं श्रीं ह्रीं योगलक्ष्मै नमः बुद्धिलक्ष्मी नमस्तुभ्यं योगमार्गप्रदर्शिनी बुद्धिसिद्धिप्रदं देहि भुक्तिमुक्तिप्रदायिनी ॐ ह्रीं श्रीं ह्रीं बुद्धिलक्ष्मै नमः भुवनलक्ष्मी नमस्तुभ्यं भुवनाधारा वाहिनीं गृहं देहि श्रियं देहि भवनं देहि मे सदा ॐ ह्रीं श्रीं ह्रीं भुवनलक्ष्मी नमः वीणालक्ष्मी नमस्तुभ्यं सदा मधुरभाषिनी गीतां देहि स्वरं देहि गानं देहि सरस्वती ॐ ह्रीं श्रीं ह्रीं वीणालक्ष्मी नमः वरलक्ष्मी नमस्तुभ्यं स्वराकर्षणभैरवी वर्णं देहि वरं देहि सुवर्णं देहि मे सदा ॐ ह्रीं श्रीं ह्रीं वरलक्ष्मी नमः कमललक्ष्मी नमस्तेऽस्तु कमलेश्वरि नमोऽस्तु ते कीर्तिं देहि शान्तिं देहि फलं देहि मे सौगन्धि ॐ ह्रीं श्रीं ह्रीं कमललक्ष्मी नमः कारुण्यलक्ष्मी नमस्तेऽस्तु कारुण्येश्वरि नमोऽस्तु ते करुणं देहि दयां देहि कृपां देहि मे करुणेश्वरी ॐ ह्रीं श्रीं ह्रीं कारुण्यलक्ष्मी नमः श्रीलक्ष्मी नमस्तेस्तु श्रिरिमहादेवी नमोस्तु ते धनं देहि जयं देहि सौख्यं देहि मे नित्यकल्याणी ॐ ह्रीं श्रीं ह्रीं श्रीमहालक्ष्मी नमः स्वर्णलक्ष्मी नमस्तेस्तु सुवर्णरूपे नमोस्तु ते सुवर्णदेहि सुचलं देहि सुदेहं देहि मे स्वर्णधारिणी ॐ ह्रीं श्रीं ह्रीं स्वर्णलक्ष्मी नमः फलरूपलक्ष्मी नमस्तेस्तु सम्पूर्णरूपे नमोऽस्तु ते फलं देहि बलं देहि धनं देहि मे फलदात्री ॐ ह्रीं శ్రీ హ్రీం ఫలూలక్ష్మీ నమ రత్నలక్ష్మీ నమస్తేస్ రత్వరి నమోస్ తే రత్నం దేహీ శ్రియం దేహీ కీర్తిందేహి మే ప్రకాశిని ఓ హ్రీం శ్రీ హ్రీం రత్నలక్ష్మీ నమకాళలక్ష్మి నమస్తేస్తు త్రికాళేశ్వరి నమోస్ జయం దేహి శ్రియం దేహి విజయం దేహి మే జ్ఞానసంప ఓ హ్రీం శ్రీ హ్రీం త్రికాళలక్ష్మై నమ బ్రహ్మాండలక్ష్మి నమస్తే స్థు జననీ మహాలక్ష్మి నమోస్ ష్టలక్ష్మి నమస్తూభ్యం నమస్తుభ్యం సర్వమోక్షప్రదాయని